अथ द्वितीयोऽध्यायः ॐ मध्यमचरित्रस्य विष्णुर्ऋषिः महालक्ष्मीर्देवता उष्णिच्छन्दः शाकम्भरी शक्तिः दुर्गाबीजम् वायुस्तत्त्वम् यजुर्वेदस्वरूपम् श्रीमहालक्ष्मीप्रीत्यर्थम् मध्यमचरित्रजपे विनियोगः ध्यानम् अक्षश्रक्परशृङ्गदेषु कुलिशम् पद्मम् धनुष्कुण्डिका दण्डम् शक्तिमसिम् च चर्म जलजम् घण्डाम् सुराभाजनम् शूलम् पाशसुदर्शने च दधीम् हस्तैः प्रसन्नानना सेवे सैरिभमर्दिनीमिह महालक्ष्मीम् सरोजस्थिताम् ॐ ह्रीं ऋषिरुवाच देवासुरमभूद्युद्धम् पूर्णमब्दशतम् पुरा महिषे सुरानामधिपे देवानाम् च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यम् पराजितम् जित्वा च सकलान् देवानिन्द्रो भोन्महिषासुरः ततः पराजिता देवाः पद्मयोनिम् प्रजापतिम् पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ यथा वृत्तम् तयोस्तद्वन्महिषासुरचेष्टितम् त्रिदशाः कथयामासुर्देवाभिभव विस्तरम् सूर्येन्द्राज्ञनिलेन्दूनाम् यमस्य वरुणस्य च अन्येषाम् चाधिकारान् स स्वयमेवाधितिष्ठति स्वर्गान्निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेन दुरात्मना एतद्वः कथितम् सर्वममरारिविचेष्टितम् शरणम् वः प्रपन्ना स्मो वधस्तस्य विचिन्त्यताम् इत्थम् निशम्य देवानाम् वचांसि मधुसूदनः चकारकोपम् शम्भुश्च भ्रुकुटीकुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्राममहत्तेजो ब्रह्मणः शङ्करस्य च अन्येषाम् चैव देवानाम् शक्रादीनाम् शरीरतः निर्गतम् सुमहत्तेजस्तच्चैक्यम् समगच्छत अतीव तेजसः कूटम् ज्वलन्तमिव पर्वतम् ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलम् तत्र तत्तेजः सर्वदेवशरीरजम् एकस्थम् तत भूर्णारीव्याप्तलोकत्रयम् द्विषा यदभूच्छाम्भवम् तेजस्तेना जायत तन्मुखम् याम्येन च भवन् केशा भागवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मम् मध्यम् चैन्द्रेण च भवत् वारुणेन च जङ्घोरो निदम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योऽर्कतेजसा वसूनाम् च कराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्दा सम्भूताः प्राजापत्येन तेजसा नयनत्रितयम् यज्ञे तथा पावकतेजसा भ्रुवौ च सन्ध्ययोस्तेजश्रवणावनिलस्य च अन्येषाम् चैव देवानाम् सम्भवस्तेजसाम् शिवा ततः समस्तदेवानाम् तेजो राशिसमुद्भवाम् ताम् विलोक्यमुदम् प्रापुरमरामगिषार्दिताः
शूलं शूलाद्वि निष्कृष्य ददौ तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रता शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवान् चापं बाणपूर्णे तथेषुधी वज्रमिन्द्रः समुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो गण्डामैरावताद्गजात् कालदण्डाद्यमोदण्डम् पाशम् चाम्बपतिर्ददौ प्रजापतिश्चाक्षपालाम् ददौ ब्रह्माकमण्डलुम् समस्तरोमकूपेषु निजरश्मीन् दिवाकरः कालश्च दत्तवान् खड्गम् तस्याश्चर्म च निर्मलम् क्षीरोदश्चामलम् हारम् अजरे च तथाम्बरे चूडामणिम् तथा दिव्यम् कुण्डले कटकानि च अर्धचन्द्रम् तथा शुभ्रम् केजूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वद्ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चाति निर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यम् च दंशनम् अम्लानपङ्गजाम् मालाम् शिरस्युरसि च परा अददज्जलधिस्तस्यै पङ्कजम् चाति शोभनम् हिमवान्वागनम् सिंहम् रत्नानि विविधानि च ददावशून्यम् सुरया पानपात्रम् धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितम् नागहारम् ददौ तस्यै दत्तेयः पृथिवीमिमा अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोच्चैः साट्टहासम् मुहुर्मुहुः तस्यानादेन घोरेण कृत्स्नमापूरितम् नभः अमायतातिमहता प्रतिशब्दो महानभूत् चुक्षुभुः सकला लोका समुद्राश्च च कम्पिरे चचालवसुधा चेलुः सकलाश्च महीधराः जयेति देवाश्च मुदा तामोच सिंहवागिनी तुष्टुवुर्मुनयश्चैनाम् भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तम् संक्षुब्धम् त्रैलोक्यममरारयः सन्नद्धाखिल सैन्यास्ते समुत्तस्तु रुधायुधाः आः किमेतदिति क्रोधादाभाष्यमहिषासुरः अभ्यदावत तम् शब्दमशेषैरसुरैर्वृतः सददर्श ततो देवीम् व्याप्तलोकत्रयान्तिशा पादाक्रान्त्या नतभुवम् किरीटोल्लिखिताम्बरा क्षोभिता शेषपातालाम् धनुर्ज्यानिस्वनेनता दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थिता ततः प्रववृते युद्धम् तया देव्या सुरद्विषा शस्त्रास्तैर्बहुधा मुक्तैरादीपितदिगन्तरम् महिषासुरसेनानीश्चिक्षुराख्यो महासुरः युयुधे चामरश्चान्यैश्चतुरङ्गबलान्वितः रथानामयुतैः षड्भिरुदग्राख्यो महासुरः अयुध्यतायुतानाम् च सहस्रेण महागणुः पञ्चाशद्भिश्च नियुतैरसिलो मा महासुरः अयुतानाम् शतैः षड्भिर्बाष्कलो युयुधेरणे गजवाजिसहस्रौघैरनेकैः परिवारितः
वृतो रथानां कोट्या च युद्धे तस्मिन्न युध्यत बिडालाख्यो युतानां च पञ्चाशद्भिरथायुतैः युयुधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्र युतशो रथनागः यैर्वृथाः युयुधः संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तो रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभून्महिषासुरः तोमरैर्बिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधः संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्च चिक्षुपुः शक्तिः केचित् पाशांस्तथा परे देवीम् खड्गप्रहारैस्तु ते ताम् हन्तुम् प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धो दुदसटो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्विबहुताशनः निःश्वासान्मुमुचेयांश्च युध्यमानारणेऽम्बिका त एव सद्यः सम्भूता गणा शतसहस्रशः युयुधुस्ते परशुभिर्बिन्दिपालासि पट्टिशैः नाशयन्तोऽसुरगणान् देवे शक्त्युपबृंहिताः अवादयन्तपटहान् गणाः शङ्कांस्तथा परे मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघानमहासुरान् पातयामास चैवान्यान् घण्टास्वन विमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यानकर्षयत् केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे विपोथिता निपातेन गदया भुवि शेरते वेमुश्च केचिद्रुधिरम् मुसलेन वृषम् हताः केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसि निरन्तराः शरौघेन कृता केचिद्रणाजिरे शेनानुकारिणः प्राणान् मुमुचुस्त्रिदशार्दणाः केषाञ्चिद्भागवश्चिन्नाश्चिन्नग्रीवास्तथा परे शिरां शिपेतुरन्येषाम् अन्ये मध्ये विदारिताः विच्छिन्नजङ्गास्त्वपरे पेतुरर्व्याम् महासुराः एकवाक्षक्षिचरणा केचिद्देव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः कबन्धा युयुधुर्देव्या गृहीत परमायुधाः नृतश्चापरे तत्र युद्धे तूर्यलयाश्रिताः कबन्धाश्चिन्नशिरसः खड्गशक्तिष्टिपाणयः तिष्ठतिष्ठेति भाषन्तो देवी मन्ये महासुराः पातितैरथनागाश्वैरसुरैश्च वसुन्धरा अगम्यासा भवत्तत्र यत्राभूत्समहारणः शोनितौघा महानद्यः सद्यस्तत्र प्रसुश्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनाम् क्षणेन तन्महासैन्यम् असुराणाम् तथाम्बिका निन्ये क्षयम् यथा वह्निस्तृणदारुमहाचयम्
సచ సింహో మహానాదముత్సృజంధుతకేసరః శరీరేభ్యోమరారీణామసూనివ విచిన్వతి దేవ్యా గణైశ్చ తైస్తత్ర కృతం యుద్ధం మహాసురైః యథైషాం తుతుషుర్దేవ పుష్పవృష్టిముచో దివి ఓం. ఇతి శ్రీ మార్కండేయ పురాణే సావర్ణికే మన్వంతరే దేవీ మహాత్మ్యే మహిషాసుర సైన్యవధో నామ ద్వితీయోధ్యాయః.